श्रीं भूर्भुवः स्वः। श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात्। श्रीं भूर्भुवः स्वः। श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात्। श्रीं
तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः
स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं
वितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः
तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्
धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं
तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात्
प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं
तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं भूर्भुवः स्वः श्रीं तस्य पितुर्वरेण्यं भर्गो देवस्य धीमहि श्रीं धियो यो नः प्रचोदयात् श्रीं